चतुर्थोऽध्यायं प्रारम्भः। ओम् कालाभ्राभां कटाक्षैररिकुलभयदां बहुनिबद्धेन्दुरेखां शङ्खं चक्रं कृपाणं त्रिशिखमपि करैरुद्वहन्तीं त्रिनेत्रां सिंहस्कन्धाधिरूढां त्रिभुवनमखिलं तेजसा पूरयन्तीं ध्यायेत् दुर्गां जयाक्षां त्रिदश परिभृतां सेवितां सिद्धिकामयीः। ॐ ऋषिरुवाच शक्रादजस्तुरगणानिघते दिवीर्ये तस्मिन् दुरात्मनि सुरारि बले च देव्या तां तुष्टिभुः प्रणति नम्रशिरोधरांसा वाग्भिप्रहर्षपुरगोद्गमचारुदेघाः देव्या यजाततमिदं जगदात्मशक्त्या निःशेषदेवगणशक्ति समूहमूर्त्या तामम्बिकामखिल देव महर्षि पूज्या भक्त्या नता स्म विदधातु शुभानि सा नः यस्या प्रभावमतुलं भगवानुनन्तो ब्रह्मा हरश्च न हि वक्तुमलं बलं च सा चण्डिकाखिल जगत्परिपालनाय नाशाय च शुभ भयस्य मतिं करोतु या श्री स्वयं सुकृतिनां भवनेष्ठ लक्ष्मी पापात्मनां कृतधियां हृदयेषु बुद्धिः श्रद्धा सतां कुलजन प्रभवश्च लज्जा तां त्वामुन्नता स्म परिपालय देवि विश्वम् किं वर्णयामतवरूपमचिन्त्यमेतत् किञ्चातिवीर्यमसुरक्षयकारि भूरि किञ्चाहवेषु चरितानि तवाद्भुतानि सर्वेषु देव्यसुरदेवगणादिकेषु हेतुः समस्तजगतां त्रिगुणापि दोषैः न ज्ञायसे हरिहरादिभिरप्यपारा सर्वास्तजाखिलमिदं जगदंशभूतम् अव्याकृता हि परमा प्रकृतिस्त्वमात्या यस्या समस्तसुरता समुदीरणेन तृप्तिं प्रजाति सकलेषु मखेषु देवि स्वाहा शिवै पितृगणस्य च तृप्तिहेतुः उच्चार्यसे त्वयि मत एव जनैस्तथा च या मुक्तिहेतुरविचिन्त्य महाव्रतात्वम् अभ्यस्यसे सूर्यतेन्द्रियतत्त्वसारैः मोक्षार्थिभिर्मुनिभिरस्तसमस्तदोषैः विद्या हि सा भगवती परमा हि देवी शब्दात्मिका सुविमलर्गीयजुषां निधानम् उद्गीतरम्यपदपाठवतां च साम्नां देवी त्रयी भगवती भवभावनाय वार्ता च सर्वजगतां परमार्तिहन्त्री मेधासि देवि विदिताखिल शास्त्रसारा दुर्गासि दुर्गभवसागरनौरसङ्गा श्रीकैटभारि हृदयैककृताधिवासा गौरी त्वमेव शशिमूलि कृत प्रतिष्ठा ईषत्सहासममलं परिपूर्णचन्द्र बिम्बानुकारिकनकोत्तमकान्तिकान्तम् अत्यद्भुतम् प्रहृदमात्तरुषा तथापि वक्त्रम् विलोक्य सहसा महिषासुरेण धृत्वा तु देवि कुपितम् भ्रुकुटीकलालम् उद्यच्छशाङ्क सदृशच्छ विजन्न सद्यः प्राणान्मोच महिषस्तदतीव चित्रम् कैर्जीव्यते हि कुपितान्तक दर्शनेन देवि प्रसीद परमा भवती भवाया सद्यो विनाशेऽसि कोपवती कुलानि विज्ञातमेतदधुनैव यदस्तमेतम्
नीतं बलं सुविबलं महिषासुरस्य तेषां मदाजनपदेषु धनानि तेषां तेषां यशांसि न च सीदति धर्मवर्गः धन्यास्तैव निभृतात्मजभृत्यधारा येषां सदाभ्युदयदा भवती प्रसन्ना धर्म्याणि देवि सकलानि सदैव कर्मान् अन्यात्मृतः प्रतिदिनं सुकृतीकरोति स्वर्गं प्रदाति च ततो भवती प्रसादात् लोकत्रयेऽपि फलदाननु देवि तेन दुर्गे स्मृता हरसि भीतिमशेष जन्तो स्वस्थै स्मृता मतिमतीव शुभां ददासि दारिद्र्य दुःख भयहारिणिकात्मधन्या सर्वोपकारकरणाय सदार्द्रचित्ता एभिर्हतैर्जगदुपैति सुखं तथैते कुर्वन्तु नामनरकाय चिराय पापम् संग्राम मृत्युमधिगम्य दिवं प्रयान्तुम् अन्वेति नूनमहितान् विनिहंसि देवी दृष्ट्वैव किं न भवती प्रकरोति भस्म सर्वासुरा नरिषु यत्र हिनो हि शस्त्रम् लोकान् प्रयान्तु रिपवोऽपिः शस्त्रपूता इत्थं मतिर्भवति तेष्टविदेति साध्वी खड्गप्रभा निकरविस्फुरणैस्तथोऽग्रैः शूलाग्रकान्तिनभेन दृशोऽसुराणाम् यन्नागता विलयमंसु मजन्तु खण्डा योग्याननं तव विलोकयतां तदेतत् दुर्वृत्तवृत्तसमनन्तपदेऽपि शीलम् रूपं तथैतद विचिन्त्य मतुल्यमन्यैः वीर्यं च हन्तृहृतदेव पराक्रमाणाम् वैरिष्वपि प्रकटितैव दयात्वयेत्थम् केनोपमा भवतु तेऽस्य पराक्रमस्य रूपं च शत्रुभयकार्यति हरिपुत्र चित्ते कृपा समरनिष्ठुरता च दृष्टा त्वय्येव देवि वरदे भुवनत्रयेऽपि त्रैलोक्यमेतदखिलं रिपुनाशनेन त्रातं त्वया समरमूर्ध्नि चेऽपि हत्वा नीता दिवं रिपुगणा भयमप्यपास्तम् अस्माकमुन्मदसुरारि भवौ नमस्ते शूलेन पाहि नो देवी पाहि खड्गेन चाम्बिके घण्टास्तनेन नः पाहि चापज्यानिस्तनेन च राज्यां रक्ष प्रतीच्याञ्च चण्डिके रक्ष दक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्यान्तथेश्वरी सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते यानि चात्यर्थघोराणि तै रक्षास्मांस्तथा भवम् खड्गशूलगदादीनि यानि चास्त्राणि तेऽम्बिके करपल्लवसङ्गीनी तैरस्मान् रक्ष सर्वतः ऋषिर्वाच एवं स्तुता सुरैर्दिव्यैः कुसुमैर्नन्दनोद्भवैः अर्चिता जगदान्धात्री तथा गन्धानुलेपनैः भक्त्या समस्तैर्त्रिशैर्दिव्यैर्धूपैस्तु धूपिता प्राह प्रसारसुमुखी समस्तान् प्रणतान् सुरान् देव्युवाच प्रियतां तेषाः सर्वे यदस्मत्त्वाभिवाञ्छितं देवा ऊचुः भगवत्या कृतं सर्वं न किञ्चिदवशिष्यते यदयं निगतः शत्रुः अस्माकं महिषासुरः यदि चापि वरो देयस्तयास्माकं महेश्वरि संस्कृता संस्कृता त्वं नो हिंसेथाः परमापदः यश्च वर्त्यस्तवैरेभिस्त्वां स्तोष्यत्यमलारणे तस्य वित्तर्थिविभवैर्धनधारादिसम्पदां वृद्धये स्वत्प्रसन्नात्मं भवेथाः सर्वदाम्बिके हर्षिरुवाच
इति प्रसादिता देवैर्जगतोऽर्थे तथात्मनः तथेच्चित्ता भद्रकाली बभूवान्तर्हिता नृपा इत्येतत्कथितं भूपा सम्भूता सा यथा पुरा देवी देवशरीरेभ्यो जगत्त्रयहितैषिणी पुनश्च गौरी देहात्सा समद्भूता यथा भवतु मथाय दृष्टदैत्यानां तथा शुम्भनिशुम्भयो रक्षणाय च लोकानां देवानामुपकारिणी तच्छृणुष्व मया ख्यातं यथावत् कथयामि ते ह्रीं ॐ इति श्रीमार्कण्डेयपुराणे सावर्ण्यकेमन्मन्त्रे देवी माहात्म्ये शक्रादिस्तुतिर्नाम चतुर्थोऽध्यायः।